जय माँ विशालाक्षी। प्रिय मित्रों, गणपति महाराज की विशेष पूजा होती है। गणपति महाराज मंगलकर्ता विघ्नहर्ता महाराज होते हैं और जिस भी मनुष्य के ऊपर संकट हो या अमंगल हो, उसके घर में मांगलिक कार्य नहीं हो पा रहे हो, संतान की प्राप्ति नहीं हो पा रही हो, विद्या में कमी आ रही हो, धन में कमी आ रही हो, तो उस स्थिति में मित्रों श्रद्धा भाव से श्री संकटनाशक गणेश स्तोत्र का पाठ नित्य प्रतिदिन करें और इस पाठ को नियंत्रित अपने घर में सुने, जिससे गणेश महाराज की आपके ऊपर कृपा दृष्टि सदैव बने रहेंगी। बोले गणेश भगवान की जय। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं।
जपेद गणपति स्तोत्रम षड्भिमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं
आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्त्रोतं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्त्रोतं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्त्रोतं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्त्रोतं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं
द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं
जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्री नित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्री नित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्री नित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्री नित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम
परमशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासस्त्रे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्विमासे फलं लभेत् संवत्सरसिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासस्त्रे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्विमासे फलं लभेत् संवत्सरसिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासस्त्रे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्विमासे फलं लभेत् संवत्सरसिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासस्त्रे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्विमासे फलं लभेत् संवत्सरसिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासस्त्रे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजर्णं धूमवर्णं तदाष्टमं
नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम् परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यम् आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं
जपेत गणपति स्तोत्रम षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णविंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं लिङ्गराजिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्याभे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं
आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा गणेशस्य प्रसादत। ओम श्री गणेशाय नमः। श्री संकटनाशक गणेश स्तोत्रम परमशीर्षा देवं गौरीपुत्रं विनायकं भक्तावास श्रीनित्यं आयुष्कामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णशृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं इंद्रादिर्णं धूमवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्दं य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या वे सर्वा